हाँ अभी लाइव आ गया, आ गया, आ गया। हाँ लाइव लिखा आ गया। देखिए आप। आ गया ना, ठीक है। ओके, शुक्र है ना। श्रूयते किल? विश्वेशं सच्चिदानन्दं वन्देऽहं योऽखिलं जगत् चरीकर्ति बरीभर्ति सञ्जरी हर्ति लीलया। तत्र इदानीं श्रूयमाणमस्ति किल? एवं तत्र महतः प्रमोदस्य अयं विषयः यदत्र श्रीमतां राममनोहरमिश्रवर्याणां तत्र तेषां प्रिया भवति भूति टीका इति तद्विषयक स्मृतिव्याख्यानमालायां काश्याः शास्त्रार्थपरम्परा प्रोफेसर् राममनोहरमिश्रवर्याः वर्तन्ते। तत्र तेषां स्मृतिव्याख्यानमालायां भूतिटीकायाः पदार्थविमर्शः इति एषा काचित् शृङ्खला प्रचलति इदानीम् एकमासात्मिका। तत्र अयं वराकोऽपि तत्र आचार्यवर्यैः अस्याः परिषदः सञ्चालकाः गुरुकल्पाः महान्तः वैयाकरणाः युवाध्यापकाः आचार्याः रमाकान्तपाण्डेयवर्याः तैः अयं सामान्यजनोऽपि तत्र आहूतः। अतः आदौ तेषां चरणारविन्दयोः प्रणतिततिः समर्प्य अत्र भूतिटीकायाः विषये किञ्चिदिव वक्तुं तत्र अभिलषामि यथामति। तत्र भूतिटीकायाः विषये इदं ज्ञातव्यं, काश्यां तावत् शास्त्रार्थपरम्परा महती तत्र प्रवर्तमाना वर्तते। पुराकालादपि सा परम्परा आसीदेव, अविच्छिन्नतया इदानीमपि अत्र प्रवर्तते। भूतिटीका तावत् यदा आविर्भूता, नाम तात्याशास्त्री वर्याः रामकृष्णशास्त्रिणः इति तेषां नाम, तैः एषा टीका यदा प्रणीता ततः प्राक् तावत् हेमवती, सर्वमङ्गला, भैरवमिश्रप्रणीता इत्यादि टीकाः तत्र यागेश्वरशास्त्री प्रणीता हेमवती, सर्वमङ्गला टीका एका शर्मसूरी विरचिता वर्तते। अनन्तरं तथैव तत्र भैरवमिश्रप्रणीता एका टीका भैरवी इति वर्तते। तत्र तावत् एताः टीकाः तत्र आसन्, तथापि किमर्थम् अस्याः टीकायाः प्रणयनस्य आवश्यकता इति किञ्चित् अवलोकनीयं प्रथमं। यतोहि परवर्तिनि काले यदा आरभ्य भूतितिलक इति सम्पूर्णं नाम अस्याः टीकायाः, तत् भवन्तः जानन्ति एव, अस्याः टीकायाः प्रणयनोत्तरम् अन्याः टीकाः एकया दृष्ट्या पश्यामश्चेत् तत्र लयं गताः। तत्र तासु तथा गौरवं नैव आद्रीयते विद्वद्भिः यथा अत्र भूतिटीकायां। तत्र कश्चन प्रसङ्गः वर्तते, तत्र कालिकाप्रसादशुक्लवर्यैः तेषां कस्मिंश्चित् पत्रे कुत्रचित् मया पठितमासीत्, भूतिप्रशंसायां किञ्चित् लिखितं। तस्य विवरणात् प्राग् एकेन श्लोकेन तत्र भूतिविषये किञ्चित् वक्तुम् अभिलषामि। भूतिं पठन् पाठयन्नेव कश्चित् भूतिं विना न विजयामुपेति, तस्मात् उभाभ्यां सह विश्वनाथः भूतिप्रियो भूतिमतः विदध्यात् अस्मान् इति तत्र अध्यार्तव्यं। तत्र भूतिप्रियः इति शब्देन तत्र एकशेषो वा अथवा तन्त्रेण वा तत्र एवं कर्तुं शक्यते। किमित्युक्ते श्लेषोऽपि तत्र वक्तुं शक्यते। भूतिप्रियः इत्युक्ते भूतिप्रियायस्य इत्युक्ते शिवपक्षे शिवः भूतिप्रियः, सः विश्वनाथः, अस्मान् भूतिमतः करोतु इति। भूतिप्रियः इत्युक्ते नाम येन तावत् ग्रन्थकर्ता नाम व्याख्याकर्ता इयं व्याख्या लिखिता तस्यापि इयं प्रियैव भवति, अतः सोऽपि अस्मान् उपकरोति। एनां व्याख्यां तत्र अत्र प्रस्तुत्य तद्रीत्या सः अस्मान् अपि भूतिमतः इत्युक्ते भूत्यां ये पदार्थाः सन्ति ते अस्मद् बुद्धिगोचराः भवन्तु, तद्विषयकं तत्र भूतिमतः करोतु इति वा। अनन्तरं भूतिप्रिय इति शब्देन
आचार्याः प्रातस्मरणीयाः राममनोहरमिश्रवर्याः अपि यतोहि तेपि तत्र भूतिप्रिया इत्येव वक्तव्यं, यतोहि भूत्यां तथा तथा तेषां गाम्भीर्यं तथा आसीत् गुरुचरणानां। यतः तत्र भूति इति टीका सामान्या टीका नास्ति, यतोहि तत्र तत्र अस्याः प्रणयनानन्तरम् एषा टीका सर्वत्रापि तत्र अध्ययनाध्यापनपरम्परायां विशिष्य उत्तरभारते परिवर्तते। तथापि गुरुमुखात् एव अध्ययनेन एषा तावत् अस्मद्हृदये गोचरा भवति, अन्यथा अस्याः अवगाहनमपि तत्र सम्यक्तया भवितुं नार्हति। तत्र कालिकाप्रसादशुक्लवर्यैः कुत्रचित् भूतिप्रशंसायां लिखितमासीत्, एतावत्पर्यन्तं यावन्ति व्याख्यानानि प्रकाशितानि परिभाषेन्दुशेखरस्य तेषु पण्डितमण्डलीषु अध्ययनाध्यापनपरम्परायां भूतेरेव महत्त्वं जेगीयते सर्वोत्कृष्टत्वेन इति। यद्यपि परिष्कारबहुलम् अतीव दुरूहं छात्रान् उद्वेलयति, तथापि केचन तादृशाः अपि अंशाः सन्ति परिभाषेन्दुशेखरस्य येषां सम्यक् ज्ञानं भूतिम् अन्तरा भवितुं नार्हति, दुःशक एव इति। यथा तत्र अनेकान्ताः एकान्ताः इति परिभाषाद्वयस्य अनुमानप्रक्रियायां यादृशं पाटवं तत्र भूतिकारेण प्रदर्शितं, तादृशं तत्र अन्यत्र द्रष्टुं न शक्यते। तद्विना च तयोः परिभाषयोः सम्यक् अवगाहनमपि न भवति इति वर्तते। अतः तदेकमस्ति। व्यपदेशिवद्वेकस्मिन् इति इत्यपि उद्धरणं तैः दत्तं कालिकाप्रसादशुक्लवर्यैः। एवं तत्र एकदेशविकृतमनन्यवत् इत्यस्यापि तत्र निर्देशः कृतः। अतः एतादृशस्थलेषु बहुषु स्थलेषु तत्र तत्र एतेषां नाम भूतिकाराणां वैशिष्ट्यं यद्वर्तते तेन इयं भूतिटीका परिभाषेन्दुशेखरं विशिनष्टि इत्यत्र नास्ति संशयः। तर्हि इदानीं किं कर्तव्यं? भूतिटीकायाः पदार्थविमर्शः इति विषयः अत्र दत्तः। तर्हि अयं तु भवति व्यापकीभूतः विषयः। तत्र यदि भूतिटीकायाः कानिचन स्थलानि स्वीकृत्य कथयामश्चेत् व्याप्यत्वं भवति। तर्हि तत्र व्याप्यत्वेन वक्तव्यं वा व्यापकत्वेन वक्तव्यं वा, अथवा कुत्रचित् केवलं तत्र एकां परिभाषां तत्र अधिकृत्य वक्तव्यं वा इति तत्र जिज्ञासायां मया तु इदमेव अनुस्रियते। तत्र कानिचन स्थलानि वर्तन्ते, तानि यथा समयं यथामति प्रतिपादयितुं तत्र ईहे। तत्र आदौ यथा मया अत्र उक्तं कालिकाप्रसादशुक्लवर्याणां लेखे यत्र आसीत् एकान्ता अनेकान्ताः इति पक्षद्वयं यद्वर्तते, तत्र यद्यपि हेमवत्याम् अपि मया अवलोकितं, यतोहि तेषां तत्र तैः यद् अनुमोदितं तेपि महान्तः विद्वांसः, तर्हि कथं वा तत्र एतस्य व्याख्यानस्य वैशिष्ट्यं तादृशमस्ति। मया तत्र मदीये श्लोके भूतिं विना न विजयामुपेति इत्यत्रापि किमर्थं तथा लिखितम् इत्युक्ते भूतिमन्तरा विजयायाः अपि अवगाहनं न भवति। अस्याः एव टीकायाः तत्र या धारा वर्तते सा धारा पल्लविता दृश्यते तत्र विजयायाम् इति। अतः एव कालान्तरे भूति विजया इति उभाभ्यां सह एव परिभाषेन्दुशेखरस्य अध्ययनाध्यापनं तत्र काश्यां तत्र इदानीमपि तत्र प्रचलति। अतः तत्र किमस्ति इत्युक्ते एकान्ताः अनेकान्ताः इति तत्र पक्षद्वयमस्ति। तत्र आदौ इत्संज्ञकाः अनुबन्धाः तेषु अवयवत्व अनवयवत्वसन्देहः इत्यतः इति यदुच्यते अवतारिकायां, तत्र तावदादौ अनेकान्ताः इति पक्षः उपस्थापितः, ततः परं वस्तुतस्तु एकान्ताः इत्येव न्याय्यम् इति। द्रष्टुं तावत् नाम अतीव अल्पीयसी परिभाषा वर्तते। एतत् परिभाषाद्वयमपि तत्र परिमाणेन तत्र अतीव अल्पीयसी भवति। तथापि तत्र पश्यन्तु भवन्तः, यथा भूतिकारेण तत्र पदार्थविमर्शः कृतः, नेतादृक्विमर्शः अन्यत्र प्राप्तुं शक्यते इति। कुतः? इदानीं पश्यन्तु, तत्र अनुबन्धाः अनेकान्ताः इति तत्र प्रतिज्ञावाक्यं स्वीकुर्मः इति मन्यतां तद्रीत्या। यथा तत्र तैः विवृतं तत् मया सङ्ग्रहेण उच्यते, यतोहि तत्र तु महान् परिष्कारः विहितः। अतः अनुबन्धाः अनेकान्ताः नाम अनवयवाः इति। तर्हि तत्र संशयः भवति, अनवयवाः अथवा अनवयवत्वभाववन्तो वा इति। तर्हि एतादृशरीत्या तत्र संशयः आयाति। एवं तर्हि अनेकान्ताः इति यदि प्रतिज्ञा क्रियते, तर्हि अनवयवत्वाभावः
तत्र अवयवत्वं नाम सन्देहः तत्र भवति खलु, नाम एकस्मिन् धर्मिणि इदानीम् अनुबन्धः एकः धर्मः, तत्र नाम धर्मिपदार्थः, तत्र एकस्मिन् धर्मिणि नानाधर्मविरुद्ध कोटिसंशयः नाम अवगाहि ज्ञानं भवति चेत् संशयः इति तस्य नाम इत्युच्यते। तर्हि प्रकृते किं भवति इदानीं, यतोहि अग्रिमाया परिभाषा वर्तते तत्र तु अवतारिका नास्ति, वस्तुतस्तु एकान्ताः इत्येव न्याय्यम् इति वर्तते। तर्हि इदानीं परिभाषाद्वयस्य युगपद तत्र एकैव अवतारिका वर्तते। तत्र तावत् किं भवति, इदानीम् अनुबन्धाः तत्र अवयवाः अथवा अनवयवाः इति खलु तत्र। तर्हि तत्र अवयवत्वप्रकारको वा अवयवत्वाभावप्रकारकसंशयो वा इति तत्र इदानीम् अस्माभिः आलोचनीयम्। तर्हि तेन किं भवति, स एव नाम एतादृशरीत्या यः सन्देहः स एव सन्देहः तत्रापि उदेति एकान्तः इति पक्षे अपि। तर्हि इदानीं कथं तत्र सा अवतारिका एवं रूपेण सङ्गच्छते, यतः अवयवविषयक अनवयवविषयक उभयविध संशयस्वरूपम् आपाततः एकविधत्वे एव पर्यवस्यति। तर्हि अन्यतरस्य उपादानेनैव पक्षतात्वसम्भवे इति पङ्क्तिः वर्तते तत्र मूले इत्युक्ते व्याख्या भूतिटीकायां। तर्हि अन्यतरस्य उपादानेनैव पक्षतात्वसम्भवे उभयविधसन्देहस्य उपादानं व्यर्थमेव किल इति चेत् भूतिकारः कथयति, प्राचीनैः साध्य तदभाव अन्यतरस्मिन् पक्षसम्बन्धावगाहिसंशयस्यैव पक्षतात्वोपगमात् इति। पर्वतः वह्निमान् इत्यनुमितौ पर्वतो वन्यभाववान् वह्निव्याप्यवान् वा इति सन्देहस्य पक्षतात्वाङ्गीकारात् इति। तर्हि अत्र या पङ्क्तिः वर्तते, एषा पङ्क्तिः, तस्याः पृष्ठभूमिं पश्यामश्चेत् तत्र अस्माभिः एवं गन्तव्यम्। आदौ तावत् द्रष्टव्यं, यथा तत्र मूले परिभाषेन्दुशेखरे यो ह्यवयवः स कदाचित् तत्रोपलभ्यत एव इत्यादिरीत्या उदाहरणवाक्यम् आदौ प्रदर्शितं व्यतिरेकव्याप्तिसमन्वितं। तस्मात् तत्र अनुबन्धाः अनेकान्ताः नाम अनवयवाः इति प्रतिज्ञावाक्यम् उद्दिश्य यो ह्यवयवः स कदाचित् तत्रोपलभ्यत एव इति उदाहरणवाक्येन व्यतिरेकव्याप्तिः तत्र सूचिता। तत्र भवन्तः जानन्ति एव अन्वयव्याप्तिः व्यतिरेकव्याप्तिः इति द्विविधतया तत्र प्रदर्श्यते खलु। तत्र अन्वयव्याप्तौ तावत् हेतुः तावत् व्याप्यः भवति, साध्यः व्यापकः भवति। यथा तत्र पर्वतो वह्निमान् धूमादित्यत्र तत्र हेतुः व्याप्यः नाम धूमः, अतः वह्निव्याप्यवान् धूमः इति तथा धूमवान् पर्वतः इत्यस्माभिः तत्र अनुमानप्रकारः उच्यते। यत्र तु व्यतिरेकव्याप्तिः तत्र किञ्चित् कथं भवति, व्यतिरेको नाम अभावः। तत्र व्यतिरेकव्याप्तौ किं भवति, साध्याभावः व्याप्यः भवति, साधनाभावश्च व्यापको भवति। एतत् सर्वं मनसि निधाय एषा पङ्क्तिः प्रवर्तातः एतत् सर्वं ज्ञातव्यं। तस्मात् साध्याभावः व्याप्यः साधनाभावश्च व्यापको भवति। तेन यत्र यत्र उदाहरणतया उच्यते यत्र यत्र वन्यभावः तत्र तत्र धूमाभावः इति व्यतिरेकव्याप्तिस्वरूपं यथा भवति, तद्रीत्या प्रकृते अनवयवत्वं साध्यमस्ति। अनेकान्ताः इत्संज्ञकाः नाम अनुबन्धाः अनेकान्ताः नाम अनवयवत्वम् इति। तर्हि अनवयवाः भवन्ति, तर्हि अनवयवत्वं साध्यं भवति। तर्हि कुतः तत्र हेतुः कः, तदर्थभूते विधेये कदापि अदर्शनात् इति हेतुः अनन्तरं प्रदर्शितः। तस्मात् अत्र तावत् किं कर्तव्यम्, इदानीम् अनवयवत्वाभावः इति वर्तते खलु, नाम अवयवत्वं व्याप्यं भवति। यतोहि हेतोः अभावः नाम तदर्थभूते विधेये कदापि अदर्शनात् इति, अदर्शनाभावः इति। तत्र अदर्शनाभावः इत्युक्ते विधेये दर्शनं तावत् व्यापकं भवति। तेन इदानीं यत्र यत्र अवयवत्वं तत्र तत्र विधेये दर्शनत्वम् इति फलितं भवति। अतः एतादृशरीत्या पूर्ववर्ती व्याख्यातारः ये आसन् तैः एतादृशरीत्या नाम विमर्शः नैव कृतः। केवलं तत्र नागेशेन या पङ्क्तिः तत्र आरब्धा अवयवत्व अनवयवत्वसन्देहः इत्यतः, तर्हि तत्र केनापि तथा न प्रदर्शितं। सामान्यतया तत्र भैरवीकारः किञ्चित् स्पृशति अनुमानप्रकारं, नाम अत्र व्यतिरेकव्याप्तिः वर्तते इत्यादिरीत्या अग्रे तावत् कथयति। परन्तु तत्र सन्देहः यः उदेति तेन एतादृशरीत्या परिष्कृत्य सर्वोऽपि पदार्थः विवेचनीयः इति ऐदं प्राथम्येन अत्रैव टीकायां लक्ष्यते। अत एव एतस्याः टीकायाः महत्त्वं। तर्हि तत्र अग्रे यदुच्यते भूतिकारेण नाम
प्राचीनैः साध्य तदभावन्यतस्मिन् पक्षसम्बन्धावगाहि संशयस्यैव पक्षतात्वोपगमात् पर्वतो वह्निमान् इत्यनुमितौ पर्वतो वह्न्यभाववान् वह्निव्याप्यवान् वा इति सन्देहस्य पक्षतात्वाङ्गीकारात् इति। तर्हि तत्र इदम् आलोचनीयम् इदानीं यत् पूर्वमुक्तं नाम तत्र इत्संज्ञकाः अनुबन्धाः तेषु अवयवत्व अनवयवसन्देहः इति यत् सा अवतारिका इव कथं सङ्गच्छति इत्युक्ते तत्र एतादृशरीत्या पक्षता स्वरूपम् अङ्गीकार्यं। तत्र किमस्ति इत्युक्ते प्राचीनाः ये आसन् तार्किकाः तैः प्राचीनैः साध्यसंशयस्यैव पक्षतात्वम् अङ्गीकृतं। तत्र साध्यसंशयो नाम साध्यप्रकारकः साध्याभावप्रकारको वा संशयः इत्यर्थः इति तत्र प्राचीनाः अभ्युपगच्छन्ति, न तु साध्यप्रकारतागत्वे सति साध्याभावप्रकारतागः संशयः इति। तेन किं जातं प्रकृते पर्वतः वह्न्यभाववान् वह्निव्याप्यवान् वा पर्वतः वह्निमान् वन्यभावव्याप्यवान् वा इत्यादि संशयानां पक्षतात्वं तत्र सङ्गच्छते इति लक्ष्यते। एतदेव भूतिकारेण तत्र परिष्कृतं, ततोपि अग्रे तत्र विचारः वर्तते। तर्हि अनया रीत्या इदानीं भूतिटीकायाः नाम कालिकाप्रसादशुक्लैः यदुक्तं नाम भूतिमन्तरा एकान्त अनेकान्त इत्यनयोः परिभाषयोः हृदयावगाहित्वमेव न भवति इति तत् वास्तवम् इदम् अस्ति। अतः तत्र पदार्थस्य विमर्शने इदं ज्ञायते नाम एतादृशवैशिष्ट्यं पूर्वं नासीत्, तत् परवर्तिनि टीका नाम लघुजटाजूट इति बृहज्जटाजूट इति व्याख्यानशास्त्रार्थकला इत्यादिषु एषैव शैली तत्र क्रोडपत्ररूपेण किञ्चित् किञ्चित् तत्र अग्रे सारिता, परन्तु आरम्भस्तु इतः एव जायते इति वक्तव्यम्। अस्याञ्च टीकायाम् अन्यद्वैशिष्ट्यं किम् अस्ति इदानीं हेमवती टीका प्राचीना भवति, एवमेव सर्वमङ्गला टीका अपि अतीव प्राचीना। तत्र हेमवती टीका हिमवत् नाम यथा तत्र हिमवती हेमवती नाम गङ्गा इति खलु उच्यते, तत्र तद्रीत्या सरलतया तत्र बहु परिष्कृतशैल्या तावत् द्वित्राः एव परिष्काराः लक्ष्यन्ते तत्र व्याख्याने सम्पूर्णव्याख्याने। तस्यां व्याख्यां तथा नासीत्। सर्वमङ्गलायां तावत् अयं शेषधर्मसूरी यः वर्तते आचार्यः स तु आचार्यविश्वेश्वरपाण्डेयस्य शिष्यः भवति इति हेतोः तद्रीत्या न्यायशैल्यां बहुत्र तत्र परिष्कृतशैल्या सर्वं लिखितवान्, परन्तु तेन किं कृतं तत्र तत्र भाष्यमतानि वार्तिककारमतानि इत्यादीनि सङ्गृह्य एकं नाम मूलानुगुणमपि उपस्थापनं कृतं। तेन तस्याः व्याख्यायाः कलेवरोऽपि वर्धितः। इदानीं भूतिटीकायां किम् अस्ति, हेमवत्यां यदुक्तम् अनन्तरं सर्वमङ्गलायामपि यत्किञ्चित् स्पृष्टं तथैव भैरवमिश्रेण दिङ्मात्रं यत् सूचितं तत्सर्वम् अत्र स्वीकृतम्। अतः तद्रीत्या एतत् अनेन इदमपि ज्ञायते भूतिकाराणां कियान् परिश्रमः आसीत्, कियत्यः नाम तत्र कियन्ति व्याख्यानानि तैः अधिगतानि स्युः गुरुमुखात्, ततः परम् एतादृशम् उत्कृष्टं व्याख्यानं नवनीतस्वरूपं यथा नवनीतं भवति तद्वत् एतादृशम् उत्कृष्टं व्याख्यानम् अस्माकं हस्तगतं जातं। तेन इदानीं बहवः विद्वांसः तत्र परश्शतान् छात्रान् तत्र ते आचार्याः व्युत्पादयन्ति इति। अतः तेषु व्याख्यानेषु यदासीत् तदत्र अनुसृतं, परन्तु तस्य परिष्कृत्य विवेचनं यद्दृश्यते तत्तु अन्यत्र नास्ति। किञ्च विजया इत्यादि टीकाः वर्तन्ते, भूत्या साकं तत्र विजयायाः अपि नाम श्रूयते। असकृत् नाम तत्र भूति विजया उभयमपि पठ्यते चेदेव क्वचित् तावत् विजयाकारस्य मतभेदः वर्तते भूतिकारेण साकं, तद्भवतु नाम। तथापि नाम एते स्वयमपि जयदेवशर्माणः स्वयमेव लिखितवन्तः कुत्रचित् किमित्युक्ते स्वपितृचरणैः साकम् अनन्तरं स्वगुरुभिः साकं तानि स्थलानि तान् विचारान् तावत् मार्गेऽपि आलोचयन्तः तथा सम्यक् अवगाह्य विलोड्य ततः परं विजयायाः तत्र प्रणयनं तैः कृतमिति। अतः एतादृशं नाम तत्र उत्कृष्टं अन्यत्र द्रष्टुं न शक्यते उत्कृष्टत्वं। तस्मादिदं ज्ञायते तत्र भूतिटीका तावत् कीदृशी वर्तते।
अतः गुरुमुखेनैव अधीयते चेत् एषा टीका आत्मसात् भवति, अन्यथा न। यतोहि यद्यपि संक्षेपेण लिखिता, तदेव तत्र कालिकाप्रसादशुक्लैः किं लिखितं, तत्र परिष्कारबहुलम् अतीव दुरूहं छात्रानुद्वेलयति, तथापि केषुचित् स्थलेषु अस्याः टीकायाः तत्र माहात्म्यमस्ति एव। अतः अनया टीकया अध्ययनेन किं भवति, अनया टीकया यादृशी व्युत्पत्तिः छात्राणाम् आगच्छति, किञ्च ये च अध्यापकाः सन्ति तैरपि बहूनि व्याख्यानानि वा अथवा गुरुमुखात् श्रुत्वा तत्र बहुविधविषयः आलोचनीयः भवति, ततः परमेव एकस्याः पङ्क्तेः गभीरः अर्थः इति। तत्र यतोहि व्याकरणं नाम तत्र अस्माभिः तत्र किमुच्यते, लाघवाय व्याकरणम् अनुस्रियते इत्यस्ति किल। अतः विपुलं व्याख्यानं नास्ति चेदपि लाघवेन परिष्कृत्य कथं लघुना उपायेन महानपि विषयः तत्र अवगाहयितुं सुशकः इत्यत्र अस्याः भूतिटीकायाः वैशिष्ट्यं वर्तते। किञ्च तत्र व्यपदेशिवदेकस्मिन् इत्यत्र पश्यन्तु, उत्कृष्टतो नाम एषैव नाम अत्र ज्येष्ठत्वकनिष्ठत्व इत्यादि विषये वर्तते खलु। आदौ तत्र व्यपदेशिवदेकस्मिन् इति परिभाषाव्याख्याने अवतारिकाया वर्तते, ननु अस्यापत्यम् इहि इति। तत्र तावत् भाष्यकार वार्तिककार सूत्रकार सर्वेषामपि मतानि सम्यक् विविक्तानि व्याख्याकारैः। तत्र व्याख्याकृद्भिः तानि मतानि सम्यक्तया विविच्य ततः परं सिद्धान्तपक्षः समुचितप्रकारेण व्यवस्थापितः। तत्तावत् अन्यत्र अवलोकयितुं न शक्यते। तत्र भवन्तः पश्यन्तु, तस्य वस्तुतः भूतिटीकायाः विषये एका कार्यशाला भवति, 10 दिनात्मिका 15 दिनात्मिका। तर्हि तत्र एते सर्वेपि विचाराः अस्माभिः आलोचयितुं शक्यन्ते इति। अतः समय नाम नियते समये तत् सर्वं तत्र वक्तुं न शक्यते। स्थालिपुलाकन्यायेन अतएव मया उक्तं, किञ्चित् तत्र स्पृष्ट्वा ज्ञातुं शक्यते कुत्र कुत्र कीदृशं वैशिष्ट्यमिति। अतः तत्रैव परिभाषायां पुनः यदा अयमेव मे ज्येष्ठः मध्यमः कनिष्ठः इति एकपुत्रसत्त्वे इति सः न्यायः यः आदृतः, तत्र ज्येष्ठत्वमध्यमत्वकनिष्ठत्वादि परिष्काराः ये प्रदर्शिताः तेव परिष्काराः विजयाकारेण इतोपि पल्लविताः। तत्र इतोपि तत्र किञ्चित् विविच्य तेन प्रतिपादिताः वस्तुतः। अतः एतादृशवैलक्षण्यं तत्र वर्तते तद्विषये। एवमेव एकदेशविकृतस्य एकदेशविकृतन्यायः यः वर्तते, तत्रापि विकृतेनापि एकदेशेन तत्त्वव्यवहारस्य यदुदाहरणं व्याख्याकारेण तत्र प्रास्तावि, यथा च तत्र समन्वितं तादृश नाम तत्र परिभाषायाः लोकन्याय सिद्धत्वं यत् वर्तते तत् कथं लोकन्यायसिद्धत्वम् इति स्पष्टप्रतिपत्तिः यथा तत्र भवति तादृशे अन्यत्र भवितुं नार्हति इति। एतादृशरीत्या रामकृष्णशास्त्रीवर्येण, तात्याशास्त्री इति तेषां नाम अपरनाम वर्तते, तैः बहु समीचीनतया एषा टीका प्रणीता वर्तते। तस्मात् अस्याः टीकायाः विषये बहु किं वा वक्तव्यं। यथा तत्र मया उक्तम् अन्यत्रापि, यतोहि इदानीं पदार्थविमर्शः इति वर्तते, परन्तु अस्यां टीकायां पूर्ववर्तिव्याख्यानानामपि तत्र उपलक्ष्यते इति उक्तं किल। यतोहि इदानीं पश्यन्तु, व्याख्यानतो विशेषप्रतिपत्तिर्न हि सन्देहादलक्षणम् इति प्रथमपरिभाषायाः व्याख्याने तत्र सन्दिग्धपदार्थः यः वर्तते, नाम तत्र किमुक्तम्, असन्दिग्धानुष्ठानसिद्ध्यर्थे अत्र शास्त्रे सन्दिग्धोच्चारणरूप आचार्यव्यवहारेण सन्देहनिवृत्तिर्व्याख्यानातिरिक्तनिमित्तानपेक्षत्वं बोध्यते इति यावत् इति पङ्क्तौ तावत् ते तावत् सन्दिग्धम् इति प्रतीकम् उद्धृत्य यथा व्याख्यान्ति तद्मया 10 वा 15 व्याख्यानानि दृष्टानि। तत्र अयं विषयः वस्तुतः नास्ति। कुतः इत्युक्ते पश्यन्तु, तत्र लिखितं सन्दिग्धं नाम सन्देहो भावेक्तः इति। सम्पूर्वकदेहधातुः यद्यपि तत्र अकर्मकः, तथापि तत्र भावार्थतान्तः अयं शब्दः वर्तते। तेन न विद्यते असन्दिग्धं, न विद्यते सन्दिग्धं नाम सन्देहः यस्मिन् इत्यर्थे। सन्दिग्ध इति यत् पदं वर्तते भावतान्त प्रकृतिक अर्ष आद्यन्तं इति एतादृशं व्याख्यानं, नाम एकस्य पदस्यैव तादृशविवेचनं तैः अनुभूतं स्यात् तत्र भूतिकारैः। किम् इत्युक्ते सर्वेपि
भाष्यकाराः किम् इत्युक्ते तत्र तत्र स्पृशन्ति, एतादृशसूक्ष्मविषयान्स्तु न आलोचयन्ति। अतः एतादृशसूक्ष्मविषयाः अत्र आलोचिताः। अतः एतादृशं व्याख्यानम् अत्र दृष्टं। ततः परम् एतत् सम्बद्धतया तदुत्तरवर्तिनः भागवतुलु हरिशास्त्रिणः इति एतेपि महान्तः वैयाकरणाः आन्ध्रदेशे तत्र विलसन्तः आसन्। तेपि काशीं गत्वा काशीनाथशास्त्रिणां सविधे एव व्याकरणम् अध्यजीगपन्। तैः नाम तैरपि तत्र परिष्कारबाहुल्येन तत्र चन्द्रिकाव्याख्यानं प्रणीतमस्ति। तस्मिन् व्याख्याने अपि एतस्य व्याख्यानस्य छविः तत्र दृश्यते इति। अनन्तरम् एवमेव तत्र अन्यदेकं स्थलं तत्र कथयितुम् अभिलषामि। सन्देहादिति प्रतीकम् उद्धृत्यैव तत्र तत्त्वप्रकाशिकाकारः यः तावत् नाम तत्त्वप्रकाशिकाकारोऽपि द्वौ वर्तेते। भैरवी तत्त्वप्रकाशिका भिन्ना, अत्र भूति तत्त्वप्रकाशिका भिन्ना। तर्हि तत्र भैरवी तत्त्वप्रकाशिकायां किमस्ति, ननु पशुवल्लोमलाङ्गुलावच्छिन्ने शक्तमिति निश्चये श्वेते नीले वा इति संशयदर्शनाद् इत्यादि तत्र वर्तते। सा पङ्क्तिः किञ्चिदिव वर्तते। तस्याः पङ्क्तेः तावत् विस्फोरणमत्र कृतं। नाम कथं तत्र विविच्य वक्तव्यम् इत्युक्ते, न हि पश्वादिपदं शृण्वन् किं पीतलाङ्गुलावच्छिन्न बोधतात्पर्येण अयमेतत् पशुपदम् उदचीचरत् उत श्वेतलाङ्गुल इत्यादि रीत्या विस्तरेण तत्र प्रत्यपादि। अतः पूर्ववर्तिनः ये वैयाकरणाः नाम व्याख्याकाराः आसन् परिभाषन्तु शेखरस्य, तेषामपि विषयाः अत्र आलोचिताः। तत्र यत् तत्त्वमासीत् तत् तत्त्वमत्र स्वीकृत्य विवृतम्। अनन्तरं पश्चाद्वर्तिभिः तानि तत्त्वानि इतोपि तत्र समीचीनतया अग्रे कथं नेतुं शक्यमासीत् इत्युक्ते अत्र एतादृशं वैशिष्ट्यमासीत्। तस्मात् एवं रूपेण एते विषयाः अत्र उपपादिताः। इतोपि अन्यदेकं स्थलं तत्र कथयामि। यदा मया एकः लेखः तत्र लिखितः आसीत्, किं छात्रः उत छात्री आहोस्वित छात्र इत्येव इति, किं छात्रा उत छात्री आहोस्वित छात्र इत्येव। नाम छात्राशब्दविषये नाम छात्रः इति पुल्लिङ्गे भवति, स्त्रीलिङ्गे किं तत्र छात्रा इति प्रयोक्तव्यं वा छात्री इति प्रयोक्तव्यं वा इत्यादि रीत्या तत्र छात्रः इत्यपि केचित् इति कश्चन पक्षः लिङ्गानुशासनानुसारेण तत्र प्रतिपाद्यते। तत्र कश्चन लेखः यदा अहं लिखन् आसं, महती समस्या तत्र समजनि। यतोहि व्याख्यातारः भिन्नभिन्नरीत्या अभिप्रयन्ति। कुत्र तत्र निर्णयः कर्तव्यः इत्युक्ते यः कोऽपि तत्र स्पष्टतया न वदति। केचन तावत् ज्ञापकसिद्धस्य असार्वत्रिकत्वम् अस्ति, अतः छात्रा इति भवति, तत्र ङीप् न सिद्ध्यति। केचन तत्र ज्ञापकसिद्धं न सर्वत्र इति तु तत्र क्वचिदेव तत्र आश्रीयते, तस्मात् ताच्छीलिकेणेपि अण्कृतानि भवन्ति इत्येतादृशरीत्या ज्ञापकेन तत्र छात्री इत्येव वक्तव्यम् इति एतादृशरीत्या आसीत्। तत्र बहूनि व्याख्यानानि तत्र दृष्टानि। दृष्टे सति किम् आयातम् इत्युक्ते, अत्र भूतिटीकायां तत्र स्पष्टं तैः निर्दिष्टम्। ज्ञापकसिद्धस्य असार्वत्रिकत्वात् छात्रा इत्येव तत्र ङीप् न इति स्पष्टं तत्र मुक्तकण्ठेन तैः लिखितम्। अन्यत्र तावत् सर्वैः इतस्ततः कृत्वा उल्लङ्घ्य गम्यते। अतः तत्र मया तत्त्वम् अन्विष्टं। नाम कथम् इदं एतैः लिखितम् इत्युक्ते, विचार्यमाणे सति तत्र ज्ञापकादिकपरिशीलनं तद् वर्तते एव, सः तत् तिष्ठतु नाम। परन्तु अवतारिकायामेव किमस्ति, ननु चौरितापसी इत्यादि रीत्या तत्र अवतारिका वर्तते। ताच्छीलिकेनेपि अण्कृतानि भवन्ति इति। तत्र छत्रादिभ्यो नः इति सूत्रेण नः क्रियते, तत्र अण्कृतानि भवन्ति इति भवतु ताच्छीलिके। तर्हि चुराशीलमस्याः इति अवतारिकायां आरब्धं, तत्रैव किञ्चित् स्फुरुतम् एतत् पठित्वा। किमित्युक्ते, अवश्यं तत्र भाष्यकाराणां मनसि वा अन्येषां मनसि वा इदं स्यात्, छत्रादिभ्यो नः इति सूत्रं वर्तते। तत्र छत्रादिगणे छत्रशब्देन निष्पन्नः यः छात्रशब्दः वर्तते, तं शब्दं त्यक्त्वा किमर्थं चौरीतापसी इति एतावत्पर्यन्तम् अनुधावनं कृतं तत्र अवतारिकालेखनवेलायां ग्रन्थकारेण। इत्युक्ते प्रथमातिकरणे कारणाभावस्य अन्याय्यत्वादिति। यतोहि चौरीतापसी इत्युक्तं चेत् न सिद्ध्यति इति तत्र आदौ तावत् आक्षेपः कृतः। छात्री इति न सिद्ध्यति इति आक्षेपस्तु नास्ति।
तर्हि एतादृशं तत्त्वं कुत्र परिशीलयितुं शक्यते इत्युक्ते एते लघु लघु विषयाः अपि बहुभिः तावत् ताच्छीलिकेणेपि अनुकृतानि भवन्ति इति परिभाषां किञ्चिदेव व्याख्याय अग्रे गतम्। एतैस्तु सः अंशः स्पृष्टः भूतिकारैः, तत्र स्पष्टं लिखितं छात्रा इत्येव इति, तत्र ङीप् न सिद्ध्यति इति लिखितं। तर्हि एतादृशं नाम प्रथमाधिकरणे कारणाभावस्य अन्यायत्व इत्यादिकं सूक्ष्मतया आलोचनेन तत्र भवति। अतः एते ये अंशाः सन्ति, एतादृश अंशाः ते भूतिमन्तरा तत्र कथमपि ज्ञातुं न शक्यन्ते। एषा या परिष्कृता शैली वर्तते तद्रीत्या तावत्, यतोहि मया कस्याश्चित् परिभाषायाः व्याख्यानम् अत्र न प्रस्तुतं विशिष्य। कारणं किम् इत्युक्ते गुरुमुखात् अत्र तावत् ये विद्यमानाः सन्ति सर्वेपि गुरुमुखात् पठन्ति, सर्वेपि तं विषयं जानन्ति, तदपि सत्यमेव। किञ्चित् भूतिटीकायाः वैलक्षण्यं कुत्र कुत्र भवति इति अहं तु दशभ्यः दिनेभ्यः किञ्चित् अवलोकयन् आसम्। तत्र स्पृष्ट्वा मया कानिचन स्थलानि तत्र चितानि। अतः एतादृशरीत्या यदि इदानीं किञ्चित् लेखनीयं चेत् लेखितुं शक्यते। अतः परिभाषाव्याख्यानं तावत् एकः प्रकारः भवितुमर्हति। अत्र भूतिटीकायाः पदार्थविमर्शः तद्विषये मया किञ्चिदिव प्रस्तुतं। तत्र अनुमानप्रकारः यः वर्तते सः अनुमानप्रकारः अन्यत्र नोपलभ्यते एव, यतोहि तत्र अनवयवत्वं वा अवयवत्वं वा इति तत्र प्रतिपादनीयं चेत् एतत् सर्वमपि कुत्र कथं सिद्ध्यति इत्युक्ते एतादृशव्याख्यानद्वारा व्युत्पत्ति लब्धेः अनन्तरमेव अस्माभिः इदं ज्ञातुं शक्यते। अतः एतादृशी या टीका वर्तते भूतिटीका, सा तावत् अतीव रमणीया टीका वर्तते। तत्र तद्विषये सर्वैः अध्येतव्या सा टीका। अवश्यं परिष्कृत्य तत्र अस्माभिः परिश्रमस्य कर्तव्यः इति वर्तते। तस्मात् मन्ये तत्र समयः कियान् जातः, मया तु समयः प्रायः अतीतः भवति, अतः उपसंजिहीर्ष्यामि अत्रैव। किमित्युक्ते एषा या टीका नाम अस्याः टीकायाः विषये मया यद्यदुक्तं सर्वोऽपि विषयः तत्र वर्तते एव, तस्मात् नावीन्यं किमपि नास्ति। परन्तु इदमेव अस्ति, गुरुमुखात् एव इयं टीका अध्येतव्या, तद्विना तु एषा तत्र भवतां हृदये न प्रविशति। किञ्च विजयाविषयेपि मया उक्तम्, अत एव भूतिं विना न विजयामुपेति इत्युक्ते विजयायाः स्पर्शोऽपि भवद्भिः भूतिम् अन्तरा कर्तुं न शक्यते, भूतिज्ञानमन्तरा। अतः एषा या टीका अनन्तरम् एताः याः टीकाः मया अत्र निर्दिष्टाः, हेमवती, सर्वमङ्गला, भैरवी, नाम एतेषां नाम्नि अपि किञ्चित् वैशिष्ट्यमस्ति। यथा तत्र भूतितिलकम् इत्युक्ते इदानीं भूतिः इत्युक्ते विभूतिः इत्यपि वर्तते, ऐश्वर्यम् इत्यपि स्वीकर्तुं शक्यते। तत्र भूतिः इत्युक्ते विभूतिः शिवस्य प्रिया भवति, अतः भूतितिलकम् इति तत्र टीकायाः नामकृतम्। अतः यथा शिवः तत्र प्रसीदति तद्रीत्या नाम परिभाषेन्दुशेखरस्य नाम परिभाषेन्दुशेखर इति पदस्य अस्माभिः यदा शिवपरतया व्याख्यानं क्रियते तत्र एते अंशाः सर्वेपि भवद्भिः पठिता एव। अतः तत्र इदं सर्वं नोच्यते। अतः तत्पक्षे तत्र भैरवी वा एतत् सर्वं नाम शिवपक्षे सर्वं युज्यते। तस्मात् भूति वा विजया वा यथा शिवं तत्र प्रसादयति तद्वत् अस्मद्हृदये विद्यमानः शिवः अनया टीकया प्रसीदतु, तेन अस्माकं यः तमः नाम अज्ञानरूपं तमः यः वर्तते तं तावत् एषा टीका दूरीकरोति, प्रकाशयति हृदये विद्यमानं भावम् इति एतावत् पर्यन्तम् उक्त्वा अमुम् अवकाशं दत्तवद्भ्यः डॉक्टर राजकुमार मिश्रवर्येभ्यः तत्र अस्याः परिषदः ये आचार्याः संस्थापकाः आचार्य रमाकान्त पाण्डेवर्याः तेषां चरणारविन्दयोः पुनः मम नमस्कारान् संसूच्य विरमामि अत्रैव विस्तरभय। धन्यवादाः। समयः अतीतो वा अस्ति?
मया तु 40 निमेषाः इति मत्वा किञ्चिदेव अत्र समापयामो वा? तो मया कानिचन स्थलानि एव तत्र दृष्टानि तद्रीत्या इतोपि समयः अस्ति इति वा? ओके। यः तावत् अशोकमिश्रमहाशयैः 40 निमेषाः एव भवन्ति इति कृत्वा मया तद्रीत्या कृतमस्ति। क्षणमेकम्। हलो हलो। हाँ हाँ हाँ, फिनिश तो कर दिया ना मैंने, उपसंहार करके। हाँ है ना इसका, ठीक ठीक। हाँ। तत्र कथं तत्र कर्तव्यमिति